श्रीमद् वाल्मीकि रामायणं सुंदरकांडं चतुर्विंशः सर्गः। ततः सीतां समस्तास्य राक्षस्यो विकृताननाः परुषानर्हां तद्वाक्यमप्रियं किं त्वम् अन्तःपुरे सीते सर्वभूतमनोरमे महार्हशयनोपेतेन वासमनु अनुमन्यसे मानुषे मानुषस्यैव भार्यात्वं बहुमन्यसे प्रत्याहारमनोरामान् नैवं जातु भविष्यति त्रैलोक्यवसुभोक्तारं रावणं राक्षसेश्वरं भर्तारमुपसङ्गम्य विहरस्व यथा सुखं मानुषी मानुषं तं तु राममिच्छसि शोभने राज्याद्वष्टमसिद्धार्थं विक्लवन्तमनिन्दिते राक्षसीनां वच श्रुत्वा सीता पद्मनिबेक्षणा नेत्राभ्यामश्रुपूर्णाभ्याम् इदं वचनमब्रवीत् यदिदं लोकविद्विष्टम् उदाहरतसङ्गताः नैतन्मनसि वाक्यं मे किल्बिषं प्रति तिष्ठति न मानुषी राक्षसस्य भार्या भवितुमर्हति कामं खादत मां सर्वा न करिष्यामि वो वचः दीनो वा राजहीनो वा यो मे भर्ता स मे गुरुः तं नित्यमनुरक्तोऽस्मि यति तं नित्यमनुरक्तोऽस्मि मनुरक्तास्मि यथा सूर्यं सुवर्चला तं नित्यमनुरक्तास्मि यथा सूर्यं सुवर्चला यथा शची महाभागा शक्रं समुपतिष्ठति अरुन्धती वसिष्ठं च रोहिणी शशिनं यथा लोपामुद्रा यथा गस्त्यं सुकन्या च्यवनं यथा सावित्री सत्यवन्तं च कपिलं श्रीमती यथा सौदासं मदयन्तीव केशिनी सगरं यथा नैषधं दमयन्तीव भैमीपति मनुव्रता यथा हमिक्ष्वाकुवरं रामं पति मनुव्रता सीताया वचनं श्रुत्वा राक्षस्य क्रोधमूर्छिताः भर्त्सयन्ति स्म परुषैर्वाक्यै रावणचोदिताः अवलीनस्य निर्वाक्या हनुमान् शिंशपाश्रुमे सीतां सन्तर्जयन्तीस्ता राक्षसीरश्रुणोत् कपिः तामभिक्रम्य संरब्धा वेपमानां समन्ततः वृषं सल्लिलि हुषीर्दीप्तान् प्रलम्बान् दशनच्छतान् ऊचुश्च परमक्रुद्धाः प्रगृह्याशु परश्वदान् नेपमर्हति भर्तारं रावणं राक्षसाधिपं साभत्स्यमानाभिमापि राक्षसीभिर्वराङ्गना सा मार्जन्ति शिंशपां तामुपागमत् ततस्तां शिंशपां सीता राक्षसीभिः समावृता अभिगम्य विशालाक्षी तस्थौ शोकपरिप्लुता तां कृशां दीनवदनां मलिनाम्बरवासिनीं भत्सयाञ्ज चक्रिरे भीमा राक्षस्यस्ता समन्ततः ततस्तु विनता राम राक्षसी भीमदर्शना अब्रवीत् कुपिताकारा कराला निर्नतोदरी सीते पर्याप्त मेतावद् भर्तुः स्नेह प्रदर्शितः सर्वत्राति कृतं भद्रे व्यवसानायोपकल्पते परितुष्टास्मि भद्रं ते मानुषस्ते कुतो विधिः ममापि तु वचः पत्यं
भुवन्त्याः कुरु मैथिली रावणं भज भर्तारं भर्तारं सर्वरक्षसां विक्रान्तमापतन्तं च सुरेशमिव वासवम् दक्षिणां त्यागशीलं च सर्वस्वप्रियवादिनं मानुषं कृपणं रामं त्यक्त्वा रावणमाश्रयः माश्रय दिव्याङ्गरागा वैदेहि दिव्याभरणभूषिता अद्य प्रभृतिलोकानां सर्वेषामीश्वरी भव अग्ने स्वाहायता देवी शचीवेन्द्रस्य शोभने किं ते रामेण वैदेहि कृपणेन गतायुषा एतदुक्तं च मे वाक्यं यदि त्वं न करिष्यसि अस्मिन् मुहूर्ते सर्वास्त्वां भक्षयिष्यामहे वयम् अन्या तु विकटा नाम लम्बमानपयोधरा अब्रवेत् कुपिता सीता मुष्टिमुद्यम्य तर्जति बहून्यप्रतिकूरूपाणि वचनानि सुदुर्मते अनुक्रोशान् मृदुत्वाच्च सोडानि तव मैथिली न च न कुरुषे वाक्यं हितं कालपुरस्कृतम् आनीतासि समुद्रस्य पारमन्यैर्दुरासदं रावणान्तःपुरे घोरे प्रविष्टा चासि मैथिली रावणस्य गृहे रुद्धा अस्माभिः त्वाभिरक्षिता न त्वां शक्तः परित्रातुमपि साक्षात् पुरन्दरः कुरुष्व हितवादिन्या वचनं मम मैथिली अलमश्रुति शृणिपातेन त्यज शोकमनर्क अनर्थकं भज प्रीतिं प्रहर्षं च त्यजन्ति नित्य दैन्यतां सीते राक्षसराजेन परिक्रीडयता सुखं जानीमहे यथा भीरु स्त्रीणां यौवन मद्रुवम् यावन्न ते व्यतिक्रामेत् तावद्दुःखमवाप्नुहि उद्यानानि च रम्यानि पर्वतोपवनानि च सह राक्षसराजेन चरत्वं मदिरारेक्षणे स्त्रीसहस्राणि ते देवी वशे स्थास्यन्ति सुन्दरी रावणं भज भर्तारं भर्तारं सर्वरक्षसाम् उत्पाट्य वाते हृदयं भक्षयिष्यामि मैथिली यदि मे व्याहृतं वाक्यं न यथावत् करिष्यसि ततश्चण्डोदरी नाम राक्षसी क्रूरदर्शना भ्रामयन्ति महच्छूलम् इदं वचनमब्रवीत् इमां हरिणशावाक्षीं त्रासोत्कम्पपयोधरां रावणेन हृतां दृष्ट्वा दौर्हृतो मे महानयं यकृत्प्लीहं महत्क्रोडं हृदयं च सबन्धनं गात्राण्यपि तथा शीर्षं खादेयमिति मे मतिः ततस्तु प्रपसा नाम राक्षसी वाक्यमब्रवीत् कण्ठमस्त्या नृशंसायाः पीडयाम किमास्यते निवेद्यतां ततो राज्ञे मानुषी सा मृतेति नात्र कञ्चन सन्देहः खाददेति स वक्ष्यति ततस्त्वजामुखी नाम राक्षसी वाक्यमब्रवीत् निशस्ये मां ततः सर्वान् समान् कुरुत पिण्डकान् विभजाम ततः सर्वादे विवादो मे न रोचते पेयमानीयतां क्षिप्रं माल्यं च विविधं बहु ततः शूर्पणका नाम राक्षसी वाक्यमब्रवीत् अजामुख्या यदुक्तं वै तदेव मम रोचते सुरा चानीयतां क्षिप्रं सर्वशोकविनाशिनी मानुषं मांसमासाद्य नृत्यामोथ निकुम्बिलाम् एवं निर्भत्स्यमाना सा सीता सुतोपमाम् राक्षसीभिर्विरूपाभिर् धैर्यमुक्त
मुत्सृज्य रोदिते इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुंदरकांडे चतुर्विंशः सर्गः।